एकादश स्कंदः अथ त्रिंशोऽध्यायः 30th chapter from sloka 21 तावत्सकल्पा ह्यभवन् परिघा मुष्टिना भृताः जग्नुर्द्विषस्तैः कृष्णेन वार्यमाणास्तु तञ्चते जगद्भिषस्तैः कृष्णेन वार्यमाणास्तु तमुच्यते प्रत्यनीकं मन्यमाना बलभद्रं च मोहिताः प्रत्यनीकं मन्यमाना बलभद्रं च मोहिताः प्रत्यनीकं मन्यमाना बलभद्रं च मोहिताः हन्तुं कृतधियो राजन् प्रत्यनीकं मन्यमाना बलभद्रं च मोहिताः प्रत्यनीकं मन्यमाना बलभद्रं च मोहिताः प्रत्यनीकं मन्यमाना बलभद्रं च मोहिताः हन्तुं कृतधियो राजन्नापन्ना आततायिनः हन्तं कृतधियो राजन्नापन्ना आततायिनः हन्तं कृतधियो राजन्नापन्ना आततायिनः प्रत्यनीकं मन्यमाना बलभद्रं च मोहिताः हन्तं कृतधियो राजन्नापन्ना आततायिनः अततावपि संक्रुद्धा उद्यम्य कुरु नन्दन अतावपि संक्रुद्धो उद्यम्य कुरु नन्दन अतावपि संक्रुद्धो उद्यम्य कुरु नन्दन एलका मुष्टिपरिघौ चरन्तु जग्नतुर्युधि एकामुष्टिपरिघो चरन्तो जघ्नतुर्युधि एकामुष्टिपरिघो चरन्तो जघ्नतुर्युधि अततापि संक्रुद्धो उद्यम्य कुरु नन्दन एकामुष्टिपरिघो चरन्तो जघ्नतुर्युधि ब्रह्मशाप उपशिष्टानां कृष्टमायावृतात्मनाम् ब्रह्मशापोपसृष्टानां कृष्णमायावृतात्मनां ब्रह्मशापोपसृष्टानां कृष्णमायावृतात्मनाम् स्पर्धा क्रोधक्षयं निन्ये वैष्णवः अग्निर्यथावनम् स्पर्धाक्षयं निन्ये वैष्णवो निर्यथावनम् स्पर्धा क्रोधः क्षयं निन्ये वैष्णवो निर्यथावनम् ब्रह्मशापोपसृष्टानां कृष्णमायावृतात्मनां स्पर्धा क्रोधः क्षयं निन्ये वैष्णवो निर्यथावनम् एवं नष्टेषु सर्वेषु कुलेषु स्वेषु केशवः एवं नष्टेषु सर्वेषु कुलेषु एवं नष्टेषु सर्वेषु कुलेषु स्वेषु केशवः अवतारितो भुवो भार इति मेनेव शेषितः अवतारितो भुवो भार इति मेनेव शेषितः अवतारितो भुवो भार इति मेनेव शेषितः
रामः समुद्रवेलायां योगमास्थाय पौरुषम् समुद्रवेलायां योगमास्थाय पौरुषम् समुद्रवेलायां योगमास्थाय पौरुषम् तत्याज लोकं मानुष्यं संयोज्यात्मानमात्मनि लोकमानुष्यं संयोज्यात्मानमात्मनि लोकमानुष्यं संयोज्यात्मानमात्मनि समुद्रवेलायां योगमास्थाय पौरुषम् तज्जाय लोकमानुष्यं संयोज्यात्मानमात्मनि रामनिर्याणमानुष्य भगवान् देवकीसुतः रामनिर्याणमालोक्य भगवान् देवकीसुतः रामनिर्याणमालोक्य भगवान् देवकीसुतः विषसादधरोपस्थे तूष्णीम् आसाद्य पिप्पलम् धरोपस्थे तूष्णीमासाद्य पिप्पलम् धरोपस्थे तूष्णीमासाद्य पिप्पलम् रामनिर्याणमालोक्य भगवान् देवकीसुतः धरोपस्थे तूष्णीमासाद्य पिप्पलम् बिभ्रच्चतुर्भुजम् रूपम् भ्राजिष्ठुः प्रभया स्वया चतुर्भुजम् रूपम् प्राजिष्णुः प्रभया स्वया चतुर्भुजम् रूपम् प्राजिष्णुः प्रभया स्वया दिशो वितिनिराकुर्वन् विधूम इव पावकः कुर्वन् विधूमिव पावकः कुर्वन् विधूमिव पावकः चतुर्भुजम् रूपम् प्राजिष्णुः प्रभया स्वया दिशो कुर्वन् विधूमिव पावकः श्रीवत्साकम् घनश्यामम् तप्तहाटकवर्चसम् श्रीवत्साङ्गम् घनश्यामम् दत्तारकवर्चसम् कौशेयाम्बरयुग्मेन परिवीतम् सुमङ्गलम् कौशेयाम्बरयुग्मेन परिवीतम् सुमङ्गलम् कौशेयाम्बरयुग्मेन परिवीतम् सुमङ्गलम् श्रीवत्साङ्गम् घनश्यामम् दत्तारकवर्चसम् कौशेयाम्बरयुग्मेन परिवीतम् सुमङ्गलम् सुन्दरस्मितवक्त्राब्जम् नीलकुन्तलमण्डितम् सुन्दरस्मितवक्त्राब्जम् नीलकुन्तलमण्डितम् सुन्दरस्मितवक्त्राब्जम् नीलकुन्तलमण्डितम् पुण्डरीकाभिरामाक्षम् स्फुरन्मकरकुण्डलम् पुण्डरीकाभिरामाक्षम् स्फुरन्मकरकुण्डलम् पुण्डरीकाभिरामाक्षम् स्फुरन्मकरकुण्डलम् सुन्दरस्मितवक्त्राब्जम् नीलकुन्तलमण्डितम् पुण्डरीकाभिरामाक्षम् स्फुरन्मकरकुण्डलम् कटिसूत्रब्रह्मसूत्रकिरीटकटकाङ्गदैः आरनूपुरमुद्राभिः कौस्तुभेन विराजितम् कटिसूत्र ब्रह्मसूत्र किरीटकटकाङ्गदैः
हारणो पुरमुद्राभिः कौस्तुभेन विराजितम् वनालापरीताङ्गम् मूर्तिम् मद्भिर्निजायुधैः कृत्वोरौ दक्षिणे पादम् आसीनम् पङ्कजारुणम् दक्षिणे पादम् आसीनम् पङ्कजारुणम् दक्षिणे पादम् आसीनम् पङ्कजारुणम् वनमालपरीताङ्गम् मूर्तिमद्भिर्निजायुधैः कृत्वोरौ दक्षिणे पादम् आसीनम् पङ्कजारुणम् मुसलावशेषाय खण्डकृते शुर्लुब्धकोजरा मुसलावशेषाय खण्डकृते शुर्लुब्धकोजरा मुसलावशेषाय खण्डकृते शुर्लुब्धकोजरा मुसलावशेषाय खण्डकृते शुर्लुब्धकोजरा मृगास्याकारम् तच्चरणम् विव्याध मृगशङ्कया चतुर्भुजम् तम् पुरुषम् दृष्ट्वा सकृतकिल्बिषः भीतः पपात शिरसा पादयोरसुरद्विषः चतुर्भुजम् पुरुषम् दृष्ट्वा सकलकिल्बिषः भीतः पपात शिरसा पादयोरसुरद्विषः अजानता कृतमिदम् पापेन मधुसूदन सन्तुमर्हसि पापस्य उत्तमश्लोकमेनव अजानताकृतमिदम् पापेन मधुसूदन क्षन्तुमर्हसि पापस्य उत्तमश्लोकमेनः यस्यानुस्मरणम् नृणामज्ञानध्वान्तनाशनम् वदन्ति तस्य ते विष्णो मया साधु कृतम् प्रभो तन्माशु जहि वैकुण्ठपाप्मानम् मृगलुब्धकम् यथा पुनरहं त्वेवं न कुर्यां च
तदतिक्रमम् यथा पुनरहं त्वेवं न कुर्यां सदतिक्रमम् यथा पुनरहं त्वेवं न कुर्यां सदतिक्रमम् तन्मासुधैर्कुण्ठपापानं मृगदुग्धकम् यथा पुनरहं त्वेवं न कुर्यां सदतिक्रमम् यस्यात्मयोगरचितम् न विदुर्विरिञ्चः आत्मयोगरचितं न विदुर्विरिञ्चः यस्य आत्मयोगरचितं न विदुर्विरिञ्चः रुद्रादयोऽस्य तनयाः पतयो गिराम्ये रुद्रादयोऽस्य तनयाः पतयो गिराम्ये रुद्रादयोऽस्य तनयाः पतयो गिराम्ये तन्मायया पिहितदृष्टय एतदज्ञः तन्मायया पिहितदृष्टय एतदज्ञः तन्मायया पिहितदृष्टय एतदज्ञः किं तस्य ते वयमसद् गतयो गृणीमः यस्य देवयसयोर्णीमः किं तस्य देवयसयोर्णीमः यस्य ज्ञानयोगरचितं विदुर्विरिञ्चः रुद्रादयोऽस्य तनयाः पतयो गिराम्ये तन्मायया पिहितदृष्टय एतदज्ञः किं तस्य देवयसयोर्णीमः श्रीभगवानुवाच भगवानुवाच श्रीभगवानुवाच मा वैर्जने त्वमुत्तिष्ठ कामयेष कुतो हि त्वं मदनुज्ञातः स्वर्गं सुकृतिनां पदम् इत्यादिष्टो भगवता कृष्णेन इच्छाशरीरिणा परिक्रम्य तं नत्वा विमानेन दिवं ययौ दारुककृष्णपदवीमन्विच्छन्नधिगम्यता वायुं तुलसिकामोदम् आग्रायाभिमुखं ययौ तं तत्र तिग्मद्युभिरायुधैर्वृतम् अश्वत्थमूले कृतकेतनं पतिम् स्नेहप्लुतात्वा निपपातपादयो स्नेहप्लुतात्मा निपपातपादयो स्नेहप्लुतात्मा
रतादवप्लुत्य स बाष्पलोचनः अपश्यतः त्वच्चरणाम्बुजं प्रभो दृष्टिः प्रणष्टा तमसि प्रविष्टा दिशो न जाने न लभे च शान्तिम् दिशो न जाने न लभे च शान्तिम् यथा दिशायामुदुपे प्रणष्टे दिशायामुदुपे प्रणष्टे यथा दिशायामुदुपे प्रणष्टे पश्यतः त्वच्चरणाम्बुजं प्रभो दृष्टिः प्रणष्टा तमसि प्रविष्टा दिशो न जाने न लभे च शान्तिम् यथा दिशायामुदुपे प्रणष्टे इति ब्रुवति सुते वैरतो गरुडलाञ्छनः समुत्पपत राजेन्द्र शाश्वध्वज उदीक्षतः सम्मन्वगच्छन् दिव्यानि विष्णुः प्रहरणानि च दिव्यानि विष्णु प्रहरणानि च दिव्यानि विष्णु प्रहरणानि च तेनाति विस्मितात्मानं सूतमाह जनार्दनः विस्मितात्मानं सूतमाह जनार्दनः तेनाति विस्मितात्मानं सूतमाह जनार्दनः तम् अन्वगच्छन् दिव्यानि विष्णु प्रहरणानि च तेनाति विस्मितात्मानं सूतमाह जनार्दनः तच्चद्वारवतीं सूत ज्ञातीनामिधनं मितः द्वारवतीं सूतज्ञातीनामिधनं मितः द्वारवतीं सूतज्ञातीनामिधनं मितः सङ्कर्षणस्य निर्याणं बन्धुभ्यो ब्रूहि मद्धशाम् सङ्कर्षणस्य निर्याणं बन्धुभ्यो ब्रूहि मद्धशाम् सङ्कर्षणस्य निर्याणं बन्धुभ्यो ब्रूहि मद्धशाम् गच्छद्वारवतीं सूतज्ञातीनामिधनं मितः सङ्कर्षणस्य निर्याणं बन्धुभ्यो ब्रूहि मद्धशाम् द्वारकायां च नस्तेयं भवद्भिश्च स्वबन्धुभिः मया त्यक्तां यदुपुरीं समुद्रः प्लावयिष्यति स्वं स्वं परिग्रहं सर्वे आदाय पितरौ च नः स्वं स्वं परिग्रहं सर्वे आदाय पितरौ च नः
अर्जुनेनाविता सर्वम् इन्द्रः प्रस्थम् गमिष्यथ सर्वमिन्द्रप्रस्थं गमिष्यथा अर्जुनेन विना सर्वमिन्द्रप्रस्थं गमिष्यथा स्वं स्वं परिग्रहं अर्जुनेन विना सर्वमिन्द्रप्रस्थं गमिष्यथा त्वम् तु मद्धर्ममास्थाय ज्ञाननिष्ठ उपेक्षकः मन्माया रचनामेता विज्ञानो विज्ञाय उपशमम् व्रज इत्युक्तस्तम् परिक्रम्य नमस्कृत्यः पुनः पुनः परिक्रम्य नमस्कृत्य पुनः पुनः इत्युक्तस्तं परिक्रम्य नमस्कृत्य पुनः पुनः तत्पादौ शिष्युपादाय दुर्मणाः प्रययौ पुरी प्रजयो पुरी प्रजयो पुरी इत्युक्तस्तं परिक्रम्य नमस्कृत्य पुनः पुनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 30ोऽध्यायः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 30ोऽध्यायः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 30ोऽध्यायः